ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव गुणं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलुदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचा नमवशिष्यम् अवपश्चातात् अवरस्तात् अवोत्तरात् अवदक्षिणात् अवचोरद्वात् अवधरात् सर्वतो मां पाहि पाहि समन्तातो वाङ्मय स्वञ्चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदं त्वत्तस्तिष्ठति सर्वं जगदं त्वयि सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ते नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवः स्वरं गणादिं गुरुमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्द्रूपम् इन्द्रोत्तरूपं नादसन्धानं संहिता सन्धि सैषा गणेशोद्धा गणकर्षि निश्रुतगाच्छन्दा गणपतिर्देवता ओम गंगणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तचतुर्हस्तं पाशमं कुशधारिणं वरदं च वरदमहस्तैर्बिभ्राणं मूषकध्वजमरत्नं लम्बोदरं शोभा कर्णकामृतवासवरक्तनालुप्ताङ्गं रक्तविष्पूजितं भक्तानुकं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यातो प्रकृतेः पुरुषात् परम् एवं ध्यायन्त्यनुतं स योगियोगिनामरः नमो व्रातपते नमो गणपते नमो ब्रह्मपते नमस्तुस्त्वमुद्राय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः।